प्रतिभा प्रज्वलन पूर्वक ए कार्यक्रम को आनुष्ठानिक भाव उद्घाटन करेंगे। आमंत्रण करुछि पंडित सदाशिव मिश्र महोदय को। ज्योति परम ब्रह्म दीप ज्योति जनार्दन दीप ज्योति हरति पापम दीप ज्योति नमोस्तुते शुभम करोतु कल्याणम आरोग्यम सुख संपदाः द्वेषबुद्धि विनाशाय आत्मज्योति नमोस्तुते आत्मज्योति प्रदीप्ताय गुरुज्योति नमोस्तुते गुरुज्योति प्रदीप्ताय ब्रह्मज्योति नमोस्तुते स्वप्रकाशो महान्तेजः सर्वत्र तिमिरापः शबाह्याभ्यन्तरं ज्योतिः दीपोऽयं प्रतिगृह्यताम् साज्यं च वर्ते संयुतं बन्धिना योजितं मया दीपगृहाणमे देव त्रैलोक्य तिमिरापः। ॐ श्री जगन्नाथ देवाय एषः दीपो स्वाहा। हरि ओम तत्सत् वेदपुरुषाय नमो नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ संगच्छध्वं संवदध्वं शम्भो मनांसि जानतां देवाभागं यथा पूर्वे संजानामन्त्रः समिते समानि समानं मनाः सह चेत्तमेषां समानमन्त्रम् अभिमन्त्रयेय समानि नमो अभिषाजुहोमि। ॐ पूर्णमदाः पूर्णमेदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। काले वर्षन्तु पर्जन्याः पृथिवीशस्य साविनी देशोऽयं क्षोभरहितः सज्जनाः सन्तु निर्भया दुर्जनाः सज्जना भूयात् सज्जनाः शान्तिमाप्नुयात् शान्तः मुच्येत बन्धनात् मुक्त्वा पुण्यान् विमोचयेत सर्वः करतु दुर्गाणि सर्वभद्राणि पश्यतु सर्वसमाप्नोतु सर्वत्र नन्दतु स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिंसा गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्तिः शान्तिः शान्तिः। अयमारम्भः शुभाय भवतु शुभं भवतु शुभं भवतु शुभानि भवन्तु। हरिः ओम्।